अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रभृति पञ्चदेशानां यात्रायां। घाना देशात् आरभते तदीययात्रायाः प्रथमचरणं। यात्राक्रमे प्रधानमन्त्री ब्राजील देशे ब्रिक्स इत्येतेन सम्बद्धे शिखरसम्मेलने अपि भवेत् सम्मिलितः। संयुक्त राज्य अमेरिका देशस्य प्रवासक्रमे विदेशमन्त्री डॉक्टर एस जयशंकरः क्वाड सम्मेलने स्वसमकक्षीयैः रक्षाविदेशमन्त्रिभिः सह चर्चां समनुष्ठितवान्। रक्षा वाणिज्य सुरक्षा समेतेषु अन्य महत्वपूर्णविषयेषु जातं विचारमन्थनम्। अमरनाथ यात्रामुद्दिश्य श्रद्धालुजनानां प्रथमसमूहस्य यात्रा आरब्धा। उपराज्यपालः मनोज सिन्हा इत्येषः हरितध्वज प्रदर्शन पुरस्सरम् एतां यात्रां प्रवर्तितवान्। हर हर महादेव इत्युद्घोषेण समं वातावरणं परिपूर्णम्। बिहारगतं निर्वाचनमालक्ष्य पटनानगरे अद्य भारतीय जनता पार्टी इत्येतस्य दलस्य प्रदेशकार्यसमितेः भवेत् उपवेशनम्। राजनाथसिंहस्य समुपस्थित्यां निर्वाचनगतां रणनीतिमाधृत्य भवेत् अत्र विमर्शः। क्रीडावार्तायां तावत् इंग्लैंड दलं विरुध्य द्वितीयां निकषस्पर्धां क्रीडितुं बर्मिंघम स्थलस्य एज्बेस्टन क्रीडाङ्गणे अवतरेत् अद्य भारतीयं क्रिकेट् दलम्। निकष शृङ्खलायां प्रथमजयेन सह समत्वमाप्तुं प्रयतेत भारतीयं दलम्। प्रवाहि वार्तानाम् अनन्तरम् इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रभृति पञ्चदेशानां यात्रायां गच्छति। असौ घानादेशात् स्वयात्रायाः प्रथमचरणम् आरभते। वैश्विकदक्षिणप्रकल्पमाधृत्य प्रधानमन्त्रिणः एषा यात्रा भारतस्य सम्बन्धम् इतोपि दृढयेत् इति विश्वस्यते। 30 वर्षेभ्यः परं भारतीयप्रधानमन्त्री कश्चन घानादेशस्य यात्रां कुर्यात् इति अवधेयास्पदम्। ततः एतस्मिन् यात्राक्रमे एव प्रधानमन्त्री ब्राजील देशे ब्रिक्स इत्येतेन सम्बद्धे शिखरसम्मेलने अपि सम्मिलितः भवेत्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायां समाचरिते केन्द्रीयमन्त्रिमण्डलोपवेशने महत्वपूर्णाः निर्णयाः गृहीतं गताः। केन्द्रीयमन्त्री अश्विनी वैष्णवः मन्त्रिमण्डलस्य निर्णयानां विषये सूचितवान्। अथ उक्तवान् यत् अनेकैः महत्वपूर्णैः निर्णयैः सममेव अनुसंधान विकास नवाचार योजनायै अपि अभिस्वीकृतिं प्रदत्तवत्। हमारे युवकों के लिए, नवयुवकों के लिए रिसर्च एंड डेवलपमेंट में नई अपॉर्चुनिटीज बने, उनके आइडियाज को प्रोडक्ट स्टेज तक ले जाने की एक फैसिलिटी बने और बहुत सारी अपॉर्चुनिटीज, जो बहुत सारे थॉट्स जो यूथ के माइंड में होते हैं, उसको चैनलाइज करने के लिए रिसर्च डेवलपमेंट एंड इनोवेशन स्कीम 1 लाख करोड़ रुपीस का ये प्रोग्राम है। प्रधानमंत्री जी का जय अनुसंधान का आपने सुना है, वो फोकस इस स्कीम में रिफ्लेक्ट होता है। तावत् प्रधानमन्त्रिणः अध्यक्षतायां केन्द्रीय मन्त्रिमण्डलेन ऐषमः राष्ट्रियखेलनीतिः अपि अभिस्वीकृता। एषः निर्णयः देशे खेलानां माध्यमेन नागरिकान् शक्तं कर्तुम् एकः ऐतिहासिकः उपक्रमः अस्ति। माननीय प्रधानमंत्री जी ने इन 11 वर्षों में स्पोर्ट्स पे एक अलग तरीके से ध्यान देके और विशेषकर ग्रामीण क्षेत्रों में जो टैलेंट है उसको आगे लाने का एक सिस्टमेटिक तरीके से आगे लाने का प्रयास किया है। उसी कड़ी में ये आज स्पोर्ट्स की पॉलिसी खेलो भारत नीति बनी है। खेलो भारत नीति के मेजर ऑब्जेक्टिव रहेगा कैसे भारत 2047 तक टॉप 5 स्पोर्टिंग नेशंस में गिनती हो भारत की। एतदतिरिच्य मन्त्रिमण्डलेन तमिलनाडुराज्ये प्रायः 19 कोटिरूप्यकाणां व्ययेन परमकुडी रामनाथपुरं खण्डयोः राष्ट्रियराजमार्गस्य निर्माणकार्यमपि अनुमोदितमस्ति। भारतस्य नवापराधिकविधीनां कार्यान्वयनस्य एकवर्षाणि साफल्येन
प्रपूरितं गतानि। एतदुपलक्ष्य न्यायप्रणाली में विश्वास का स्वर्णिम वर्ष नामाख्यः एकः महत्वपूर्णः कार्यक्रमः समायोजितं गतः। नवदिल्ली स्थिते भारतमण्डपम् इत्यत्र गतदिने आयोजिते कार्यक्रमे केन्द्रीय गृहमन्त्री अमितशाहः मुख्यातिथित्वेन सहभागितां कृतवान्। अत्रान्तरे अमितशाहः नवविधिसम्बद्धानां पुस्तकानां विमोचनमपि कृतवान्। कार्यक्रमं सम्बोधयन् केन्द्रीय गृहमन्त्री अमितशाहः कथितवान् यत् एते नूतनाः विधयः भविष्ये आपराधिकन्यायप्रणालीं साकल्येन परिवर्तयिष्यन्ति। बिहारगतं निर्वाचनमालक्ष्य पटनानगरे अद्य भारतीय जनता पार्टी इत्येतस्य दलस्य प्रदेशकार्यसमितेः उपवेशनं भवेत्। एतस्मिन् उपवेशने राजनाथसिंहस्य समुपस्थित्यां निर्वाचनगतां रणनीतिमाधृत्य विमर्शः भवेत्। अत्रान्तरे रक्षामन्त्री राज्यस्य भाजपा कार्यकर्तृभ्यः जयमन्त्रमुद्दिश्य कार्यार्थं प्रेरयिष्यति। एतस्मिन् उपवेशने ऐषमः विधानसभा निर्वाचने जयम् आलक्ष्य विजयसङ्कल्पं समेत्य अनेके प्रस्तावाः अभ्युपगताः भविष्यन्ति। संयुक्तराज्यामेरिकादेशस्य प्रवासक्रमे विदेशमन्त्री डॉक्टर एस जयशंकरः क्वाड सम्मेलने स्वसमकक्षीयैः रक्षाविदेशमन्त्रिभिः सह चर्चां समनुष्ठितवान्। तत्र रक्षा वाणिज्य सुरक्षा समेतेषु अन्यमहत्वपूर्णविषयेषु जातं विचारमन्थनम्। विदेशमन्त्री डॉक्टर एस जयशंकरः संयुक्तराज्यामेरिकादेशे स्वीयम् ऑस्ट्रेलियादेशीयं समकक्षमपि मिलितवान्। क्वाड इति सम्मेलनात् पृथक् द्विपक्षीये एतस्मिन् मेलनावधौ द्वयोः देशयोः सम्बन्धानां दृढीकरणे चर्चा सञ्जाता। डॉक्टर एस जयशंकरः एक्स इत्यत्र सामाजिके सञ्जालपटले लिखितवान् यत् ऑस्ट्रेलियादेशस्य विदेशमन्त्रिणं पेन्नी वोंग इत्येतं मिलित्वा प्रसन्नताम् अनुभवामि। अस्माकं चर्चाः व्यापकरणनीतिकसहभागितायाः विश्वासं द्योतयन्ति। विदेशमन्त्री इतोपि कथितवान् यत् भारते तदीयस्वागतार्थं समुत्सुकः अस्मि। नेपालदेशे सञ्जाते एकोनविंशे विश्वसंस्कृतसम्मेलने विदुषां सङ्गमः दृष्टिं गतः। तत्रैव संस्कृतजगतः प्रसिद्धायाः सम्भाषणसन्देश इत्याख्यायाः मासिकपत्रिकायाः सहसम्पादकः डॉक्टर सचिन कठाले वर्यः उपस्थितः आसीत्। अनेन महोदयेन सह संवादं कृतवान् अस्मदीयः वार्ताहरः डॉक्टर नारायणदत्तमिश्रः। अवलोकयन्तु। सम्भाषण संदेश इत्याख्यायाः पत्रिकायाः सम्पादकरूपेण अत्र यः प्रथितः सचिन कठाले वर्यः असौ अस्मत् समक्षम् उपस्थितः। तेन सह तत्र संवादं विधाय जानीमः यत् संस्कृतसंसारे नावीन्यं किं स्यात्, इतोपि वैविध्यं किं स्यात् इति। नमो नमः महोदय। नमो नमः। तावत् कृपया ज्ञापयन्तु यत् किं नावीन्यं किं वैविध्यं च सम्भाषणसन्देशपत्रिकायां स्यात् इतोपि अथ नाम समग्रे संस्कृते क्षेत्रे अपि। वयं तु तत्र सन्देशे पूर्वमपि वार्तावली तद्विषये सहृदयतया प्रकाशितवती एव। इदानीं तत्रत्याः कथाः काश्चन गृहीत्वा वयं संस्कृतस्य प्रथमं पॉडकास्टिंग आरब्धवन्तः स्मः। महान् सन्तोषः सः। तत्र सहस्राधिककथाः सन्देशे प्रकाशितपूर्वः। तासु प्रायः 500 कथाः गृहीत्वा वयं पॉडकास्टिंग आरब्धवन्तः। अत्यन्तं सन्तोषस्य विषयः। पॉडकास्टिंग करणसमये तत्र संस्कृतभाषा चेतव्या भवति। सा भाषा एव नासीत् अस्तित्वे, सा पर्यायः एव नासीत् अस्तित्वे। तं अत्यन्तं कलहं कृत्वा इति वक्तुं शक्यते, युद्धं कृत्वा वयं संस्कृतं तत्र आनीतवन्तः। इदानीं तत्रैव अस्माकं पॉडकास्टिंग चलति। प्रायः 10 माध्यमेषु स्टोरीटेल अस्ति, स्पॉटिफाई अस्ति, अमेज़ान् म्यूजिक् अस्ति। तत्र इदानीं ताः बालकथाः बालमोदिनी नाम्ना प्रकाश्यते। सन्देशपत्रिका यद्यपि संस्कृतलिप्या अस्ति, सा संस्कृतेतरलिपित्रये एतावता उपलब्धा अस्ति। अग्रे इतरलिपिषु अपि याः देवनागरी भिन्नाः भारतीयलिप्यः स्युः तत्रापि उपलब्धाः भवेयुः इति अपरं नावीन्यं शीघ्रमेव परिकल्पयिष्यते। अत्र नाम चर्चाक्रमः अपि जातः, यत्र न केवलं सम्भाषणसन्देशपत्रिकायाः एव विषये अपि तु नाम सर्वेषु क्षेत्रेषु संस्कृतसम्बद्धेषु किं नावीन्यं स्यात्। गतानुगतिगता अस्माभिः त्यक्तव्या भवेत्। सामान्यतया बहुभिः ज्येष्ठैः सह तदा तदा परामर्शः भवति। PhD विषयाः भवन्ति अद्यत्वे। के विषयाः इति पृष्टे सति तुलनात्मकम् अध्ययनं, विमर्शात्मकम् अध्ययनं, तेन कः लाभः भवति इति प्रश्नः तु उद्भवति। संस्कृतेतरक्षेत्रे यः कोऽपि संशोधनविषयः यदा उपस्थाप्यते तदा जगतः किञ्चन कल्याणं दृश्यते।
एतादृशैः विमर्शात्मकादिभिः अध्ययनैः नूतनं किमपि सेत्स्यति इति तु शङ्केऽहम्। अतः तत्र नावीन्यं भवेत्। संस्कृतं कथं जगतः उपकारं कुर्यात्, संस्कृतेन कथं समाजस्य हितं स्यात्, संस्कृतेन कथं वैश्विकसमस्यानां समाधानं स्यात्। उदाहरणं तावत् अद्य कस्मिंश्चित् स्थाने एकः विषयः उपस्थापितः, आतङ्कवादादीनां निर्मूलने संस्कृतस्य भूमिका। अत्यन्तम् अहं चिन्तयामि हृद्यः विषयः। एतादृशानि नूतनानि चिन्तनानि यदा संस्कृतज्ञाः आविष्कुर्युः, पञ्चशः संस्कृतज्ञाः यदा मिलन्ति, तदा संस्कृतेन वयं किं कर्तुं शक्नुमः, संस्कृतार्थं वयं किं कर्तुं शक्नुमः इति यदि विषयाणाम् उपस्थापनं ते कुर्युः, अहं मन्ये सर्वविधं नावीन्यं वयं परिकल्पयितुं शक्नुमः। बहुशः धन्यवादः। तावत् अत्र यथा युगं संस्कृतं प्रासङ्गिकं कर्तुं बहु किमपि अस्ति। दृश्याङ्कनकारेण नवीनकुमारेण सह नारायणदत्तमिश्रः, काठमाण्डूनगरतः, DG न्यूस् इत्येतदर्थम्। एतेन सहैव एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।